विभूतिपादः अथ विभूतिपादः देशबन्ध चित्तस्य धारणं तत्र प्रत्ययैकतानता ध्यानं तदेव अर्थमात्रनिर्भासं स्वरूप शून्यमिव समाधिः त्रयमेकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयमन्तरङ्गम् पूर्वेभ्यः तदपि बहिरङ्गम् निर्बीजस्य व्युत्थाननिरोध संस्कारयो अभिभव प्रादुर्भावौ निरोधक्षण चित्तान्वयो निरोध परिणामः तस्य प्रशान्त वाहिता संस्कारात् सर्वार्थ तैकाग्रतयो क्षयोदयौ चित्तस्य समाधि परिणामः ततः पुनः शान्तोदितौ तुल्य प्रत्ययौ चित्तस्य एकाग्रता परिणामः एतेन भूतेन्द्रियेषु धर्म लक्षण अवस्था परिणामा व्याख्याता शांत उदित अव्यपदेश्य धर्मानुपाति धर्मी क्रमान्यत्वं परिणामान्यत्वे हेतुः परिणामत्रय संयमात् अतीतानागतज्ञानं शब्दार्थ प्रत्ययानां इतरेतरा ध्यासात् संकरः तत्प्रविभाग संयमात् सर्वभूत कृतज्ञानं संस्कार साक्षात्करणात् पूर्वजातिज्ञानं प्रत्ययस्य परचित्तज्ञानं न च तत्सालम्बनं तस्या विषये भूतत्वात् कायरूपसंयमात् तद्ग्राह्य शक्तिस्तंभे चक्षु प्रकाश संप्रयोगे अंतर्धानम् सोपक्रमम् निरुपक्रमं च कर्म
तत्संयमात् तत्संयमात् अपरान्त अपरान्त ज्ञानम् ज्ञानम् अरिष्टेभ्यो वा अरिष्टेभ्यो वा मैत्र्यादिषु मैत्र्यादिषु बलानि बलानि बलेषु बलेषु हस्तिबलादीनि अस्तिबलादीनि प्रभृत्या प्रभृत्या लोकन्यासात् लोकन्यासात् सूक्ष्मव्यवहित सूक्ष्मव्यवहित विप्रकृष्टज्ञानम् विप्रकृष्टज्ञानम् भुवनज्ञानम् भुवनज्ञानम् सूर्ये संयमात् सूर्ये संयमात् चन्द्रे चन्द्रे ताराव्यूहज्ञानम् ताराव्यूहज्ञानम् ध्रुवे ध्रुवे तद्गतिज्ञानम् तद्गतिज्ञानम् नाभिचक्रे नाभिचक्रे कायव्यूहज्ञानम् कायव्यूहज्ञानम् कण्ठकूपे कण्ठकूपे क्षुत्पिपासानिवृत्तिः क्षुत्पिपासा निवृत्तिः कूर्मनाड्याम् कूर्मनाढ्याम् स्थैर्यम् स्थैर्यम् मूर्धज्योतिषि मूर्धज्योतिषि सिद्धदर्शनम् सिद्धदर्शनम् प्रातिभाद्वा प्रातिभाद्वा सर्वम् सर्वम् हृदये हृदये चित्तसंवित् चित्तसंवित् सत्त्वपुरुषयो सत्त्वपुरुषयो अत्यन्ता अत्यन्ता संकीर्णयो संकीर्णयो प्रत्यया प्रत्यया विशेषो विशेषो भोग भोग परार्थत्वात् परार्थत्वात् स्वार्थसंयमात् स्वार्थसंयमात् पुरुषज्ञानम् पुरुषज्ञानम् ततः प्रातिभ ततः प्रातिभ श्रवण श्रावण वेदन वेदन आदर्श आदर्श आस्वादवार्ता आस्वादवार्ता जायन्ते जायन्ते ते ते समाधा समाधा उपसर्गा उपसर्गा व्युत्थाने व्युत्थाने सिद्धयः सिद्धयः बन्धकारण बन्धकारण शैथिल्यात् शैथिल्यात् प्रचार प्रचार संवेदनाच्च संवेदना च चित्तस्य चित्तस्य परशरीराभेशः परशरीरावेशः उदानजयात् उदानजयात् जल जल पङ्ख पङ्क कण्टकादिषु कण्टकादिषु असङ्ग असङ्ग उत्क्रान्तिश्च उत्क्रान्तिश्च समानजयात् समानजयात् ज्वलनम् ज्वलनम् श्रोत्राकाशयो श्रोत्राकाशयो सम्बन्धसंयमात् सम्बन्धसंयमात् दिव्यं श्रोत्रम् दिव्यं श्रोत्रम् कायाकाशयो कायाकाशयो सम्बन्धसंयमात् सम्बन्धसंयमात् लघुस्थूल लघुतूल समापत्तेश्च समापत्तेश्च आकाशगमनम् आकाशगमनम् बहिर बहिर कल्पिता वृत्तिः कल्पिता वृत्तिः महाविदेहा तत् महाविदेहा तत् प्रकाश प्रकाश वर्णक्षयः वर्णक्षयः स्थूल स्थूल स्वरूप स्वरूप सूक्ष्म सूक्ष्म अन्वय अन्वय अर्थवत्वसंयमात् अर्थवत्वसंयमात् भूतजयः भूतजयः ततो ततो अणिमादि अणिमादि प्रादुर्भाव प्रादुर्भाव कायसम्पत् कायसम्पत् तद्धर्माणविघातश्च तत्
धर्माणभिघातश्च रूपलावण्य रूपलावण्य बलभज्र बलवज्र संहननत्वानि संहरणत्वानि कायसम्पत् कायसम्पत् ग्रहण ग्रहण स्वरूप स्वरूप अस्मिता अस्मिता अन्वय अन्वय अर्थवत्वसंयमात् अर्थवत्वसंयमात् इन्द्रियजयः इन्द्रियजयः ततो ततो मनोजवित्वं मनोजवित्वं विकरणभाव विकरणभाव प्रधानजयश्च प्रधानजयश्च सत्त्वपुरुष सत्त्वपुरुष अन्यता अन्यता ख्याति ख्याति मात्रस्य मात्रस्य सर्वभावाधिष्ठातृत्वं सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च सर्वज्ञातृत्वं च तद्वैराग्यादपि तद्वैराग्यादपि दोषबीजक्षये दोषबीजक्षये कैवल्यं कैवल्यं स्थान्युपनि स्थान्युपने मन्त्रणे मन्त्रणे सङ्गस्मयाकरणं सङ्गस्मयाकरणं पुनरनिष्ट पुनरनिष्ठ प्रसङ्गात् प्रसङ्गात् क्षण क्षण तत्क्रमयो तत्क्रमयो संयमात् संयमात् विवेकजं ज्ञानं विवेकजं ज्ञानं जातिलक्षण जातिलक्षण भेषै देशै अन्यता अन्यता अनवच्छेदात् अनवच्छेदात् तुल्ययो तुल्ययो तत तत प्रतिपत्तिः प्रतिपत्तिः तारकं तारकं सर्वविषयं सर्वविषयं सर्वथा विषयं सर्वथा विषयम् अक्रमं चेति अक्रमं चेति विवेकजं ज्ञानं विवेकजं ज्ञानं सत्त्वपुरुषयो सत्त्वपुरुषयो शुद्धिसाम्ये शुद्धिसाम्ये कैवल्यं कैवल्यम् इति इति पातञ्जलयोगदर्शने पातञ्जलयोगदर्शने विभूतिपादः विभूतिपादः ॐ